नमस्कार न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चावानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने वातस्त्वनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहिलालसतया विधेया शक्यता त्वत्सरणयोर्याच्युतिरभूत् तदे तद् जननि सकलोद्धारिणी शिवे कुपुत्रो जायेत क्वचिदपि पुमाता न भवति पृथिव्यां पुत्रास्ते जननि भवः सन्ति सरला परं तेषां मध्ये विरलतललोहं तव सुतः मदीयोयं त्यागं समुचितमिदं नो तव शिवे पुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्स्तव चरणसेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयस्तव मया तथापि तं स्नेहं मयि निरुपमं यत्कुपुरुषे पुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधविधिसेवा कुलतया वयापञ्चीतेरोधिकमनीते तु वयसि इदानीं चेत् मातस्त्व यदि कृपानापि भविता निरालम्बो लम्बो दरजननिकन्यामिशरणम् स्वपाको जलपाको भवति मधुपाकोपमगिरा निरातङ्कोरङ्को विहरति चिरङ्कोटिकनकै विसति विशति फलमिदम् जनः को जानी ते जननी जपनीयं जपविधो चिताभस्माले पोगरलमसनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपति कपाली भूतेशो भजति जगदीशैकपदवी भवानी तत्पाणि ग्रहणपरिपाटी फलमिदं न मोक्षाकाङ्क्षा च न मे न विज्ञानापेक्षा शशिमुखसुखेच्छापि न पुनः अतस्वां संज्ञा जननि जननं यातु मम वै मृडानीरुद्ध णी शिव शिव भजानीति जपतः नाराधितासि विना विविधोपचारे भी किं वृक्षचिन्तनपलनं कृतं वचोभि श्यामे त्वमेव यदि किञ्चनं मयि दत्से कृपा उचितलम्बं परं तदेव आपत्सु मग्नं स्मरणं त्वदीयं करोमि दुर्गे करुणामणेशी नेतत्सतं मम भावयिथा सुधातृशातां जननी स्मरन्ती किं परिपूर्णा करुणास्ति चेन् अपराध परंपरा परंग नहीं माता समुपेक्षते सुतम मत्सम पात की नास्ते आप अग्नि तमान ही महादेवी यथा योग्यम तथा कुरु यथा योग्यम तथा कुरु जय माता दी